प्रेषाम्बिकाभ्यां नमः। पादयोः पाद्यं जलं समर्पयामि, हस्तयोः अर्घ्यं जलं समर्पयामि, मुखे आत्मनीयं जलं समर्पयामि, स्नानाङ्गात्मनीयं जलं समर्पयामि, स्नानीयम्। ओम लंबोदरं परम सुंदरमेकदन्तं रक्तांबरं त्रिनयनं परमं पवित्रं मुद्यद्दिवाकर्णिभोज्ज्वलकान्तिकान्तं विघ्नेश्वर सकलविघ्नहरं नमामि। प्रणम्यदेवं गौरीपुत्रं विनायकं भक्तावासं नित्यमायुष्कामार्थिसिद्धे प्रथमवक्रतुण्डं च एकदन्तं द्वितीयकां तृतीयं गजपिङ्गाक्षं गजवक्त्रं चतुर्थं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं धूम्रवर्णं तथाष्टमं नवमं भारतं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशतं पठेन्द्रान्विनवहन्तज्जासरभित्तिकरं परं विद्याधीलपदे विद्याधनाधीलपदे धनान् पुत्राधीलपदे पुत्रान् मोक्षाधीलपदे गतिं च भेर्गणपति स्तोत्रं सर्विलमासैः फलं वेद संवत्सरे नित्यं च लभते नाथ संशयः अष्टभ्यो ब्राह्मणेभ्यश्चार्घित्वाय सर्वेदसिद्ध्या भवे सर्वागणे सतिप्रसादतः। स्नान कराएंगे आप। चलो जल्दी श्रृंगी जल छोड़ो महाराज। बच्चे बस किसान बाद में होगा। ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभ्रजत्राः स्थिरैरङ्गैर्दृष्ट्वागुंशतनभृपशेमहि देवहितं जदायुः। ओम हरि ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्माणि त्वं साक्षात् आत्मासि नित्यं नित्यं वच्मि सत्यं वच्मि अवतु माम् अवतारम् अवसुतारम् अवधातारम् अवधातारम् अवानुचारम् अवशिष्याम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाध्रात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं मामयस्त्वं चिन्मयः त्वमानन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दादिदेवोऽसि प्रत्यक्षं ब्रह्मासि ज्ञानमयोऽसि सर्वं जगदिदं तत्त्वं जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयलयमीशिति सर्वं जगदिदं त्वयि प्रार्थयति रामो नलो निलोलभाजं चत्वारि वाक्यपदानि त्वं गुणक्रियातीतः त्वमकालक्रियातीतः त्वमदेहक्रियातीतः त्वं मूलाधारितोषनित्यं त्वं क्रियात्मकः त्वां योगिनो ध्यायति नित्यं त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वमिन्द्रः त्वम् अग्निस्त्वं वायुस्त्वं सूर्यः त्वं चन्द्रमास्त्वं ब्रह्मभूवः गणादेवमुच्चारणं तदन्तरमनुस्वारः परद्रः हृदेन्द्रत्वं तारेण रुद्धाय तत्तमनसरूपाङ्गकारः बुलरूपाङ्गारो मध्यरूपमनस्वारः सान्द्ररूपं बिन्दुरुत्तररूपं आदः संधानं संहिता सन्धिशीषा गणेश विद्या गणपतिः नित्यदयाति छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः। एकदन्तायुधमहि वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं तरहस्तं पाशमङ्कुशधारम् अभयं वरदं मस्तविभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तभाषणं रक्तगन्धानं लिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तान् कपिलं देवं जगत्कारणमच्चं मातृभूतं च शिष्यादविकृतेः एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो गणपतये नमो गणपतये नमः गणपतये नमः लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमो नमः। हिरण्यवर्णां हरणीं सुवर्णरजतन्तां लक्ष्मीं जातवेदो महावः श्यामावः जातवेदो लक्ष्मीमनुगामिनीं यस्यां गामशं पुरुषानहमशुर्वान्मध्यमस्तिनाथ प्रबोधिनीं धियं देवीं उपमुखे श्रीर्मादेवी जुस्तां कां शोषमुदां माधुरां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामेव बहुवे श्रियं चन्द्रां प्रभासां मेधा ज्वलन्तीं श्रियं लोके देवीं दुष्टामुदारां तां पद्मिनीं शृण्वन्प्रपद्ये लक्ष्मीं तां त्वां नरोमि आदित्यप्रणेत